न भूमिर्न तोयन्न तेजो न वायुः न खन्नेन्द्रियो वा न तेषां समूहः अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेको वशिष्ठः शिवः केवलोऽहम्। अहम कर्ता भोक्ता सुखी दुखी इति प्रतीतयः भ्रमात्मिकाः भवन्ति। तस्मात् अध्यासः आत्मानात्मनोः इतरेतराध्यासः संभावितो भवति। तस्मात् तस्य अध्यासस्य कारणभूतं भावरूपम् अज्ञानम् अपि संभावितं भवति। तत्र पूर्वपक्षिणा पूर्वम् आक्षेपावसरे आत्माश्रयादिदोषाः अभिहिताः आसन्। यदि आत्मानात्मनोः अध्यासः भवतीत्युच्यते चेत् तत्र आत्माश्रयादिदोषाः वर्तन्ते इति पूर्वपक्षिणा पूर्वमभिहितमासीत्। ते एव दोषाः इदानीम् अज्ञाने अपि शङ्क्येरन्। तस्मात् सिद्धान्ती तान् दोषान् निवारयति। न च आत्माश्रयादिदोषप्रसङ्गः। आत्माश्रयः आदिपदेन अन्योन्याश्रयः व्याघातः अनवस्था इत्येते दोषाः ग्राह्या भवन्ति। अज्ञानविषये एतेषां दोषाणां प्रसङ्गो नास्ति। कुतो नास्ति? पूर्वपक्षी तु दोषाः सन्तीत्येव वदेत्। तदा सः पूर्वपक्षी प्रष्टव्यः अज्ञानविषये ये दोषाः शङ्क्यन्ते ते दोषाः अज्ञानस्य उत्पत्तौ भवन्ति वा ज्ञप्तौ भवन्ति वा इति विकल्पः। उत्पत्तौ दोषाः सन्ति वा ज्ञप्तौ दोषाः सन्ति वा इति विकल्पः। उत्पत्तौ दोषाः इत्युक्ते यदि अज्ञानस्य उत्पत्तिः
भवति चेत् तस्य उत्पत्त्यर्थम् अन्यः अज्ञानः अपेक्षितः, अन्यदज्ञानम् अपेक्षितम्। अज्ञानस्य उत्पत्त्यर्थम् अज्ञानम् अपेक्षितम् इति चेत् उत्पत्तौ आत्माश्रयदोषो भवति। अज्ञानस्य उत्पत्तिः अज्ञानम् आश्रित्य वर्तते इति चेत् आत्माश्रयदोषो भवति। यदि अज्ञानस्य उत्पत्तिः अन्यत् अज्ञानम् आश्रित्य वर्तते इत्युच्यते चेत् तर्हि अन्योन्याश्रयः, अनवस्था इत्येतादृशाः दोषाः भवेयुः। किञ्चित् इतोपि स्पष्टतया वक्तव्यमिति भाति। एकम् अज्ञानं वर्तते इत्युच्यते। इदम् अज्ञानम् उत्पन्नं चेत् तस्य कारणं किञ्चित् वक्तव्यं भवति। सिद्धान्तिनः मते सर्वस्यापि अध्यस्तस्य कारणम् अज्ञानं भवति। नाम यदि इदम् अज्ञानम् उत्पद्यते तर्हि तदर्थम् अज्ञानम् अपेक्षितम्। अस्य अज्ञानस्य उत्पत्त्यर्थं यद् अज्ञानम् अपेक्षितं तत् इदमेव अज्ञानं वा अन्यदज्ञानं वा। यदि इदमेव अज्ञानम् अस्य उत्पत्तौ कारणम् इति उच्यते चेत् तदा किं भवति? आत्माश्रयदोषो भवति। यथा अहमेव मम पिता इत्युच्यते चेत् आत्माश्रयदोषो भवति। मम पिता अहमेव इति वक्तुं न शक्यते खलु। तथैव अस्य अज्ञानस्य उत्पत्तौ इदमेव अज्ञानं हेतुरित्युच्यते चेत् आत्माश्रयदोषो भवति। अपि च अस्य अज्ञानस्य उत्पत्तिः अन्यस्मादज्ञानात् भवति इत्युच्यते चेत् तदा पुनः प्रष्टव्यं भवति तत् अज्ञानं कथमुत्पन्नम् इति। तदन्यदज्ञानं कथमुत्पन्नम् इति प्रष्टव्यम्। तस्य अज्ञानस्य उत्पत्त्यर्थम् अन्यदप्यज्ञानं कल्प्यं भवति। यदि तद्वितीयम् अज्ञानं प्रथमादज्ञानात् उत्पन्नम् इत्युच्यते चेत् तर्हि अन्योन्याश्रयः स्यात्। प्रथमम् अज्ञानं द्वितीयस्मादज्ञानात् उत्पन्नम्, द्वितीयम् अज्ञानं प्रथमादज्ञानात् उत्पन्नम् इति अन्योन्याश्रयः स्यात्। एवम् अन्योन्याश्रयदोषः। अपि च यदि द्वितीयम् अज्ञानं तृतीयादज्ञानादुत्पन्नम् इत्युच्यते चेत् तर्हि तत् तृतीयमज्ञानं कस्मादुत्पन्नम्? यदि तृतीयम् अज्ञानं प्रथमादज्ञानादुत्पन्नम् इति चेत् तत्र चक्रकापत्तिः, चक्रकदोषो भवेत्। प्रथमं द्वितीयादुत्पन्नं, द्वितीयं तृतीयादुत्पन्नं, तृतीयं प्रथमादुत्पन्नम् इति चक्रकापत्तिः स्यात्। अयं चक्रकदोषः इत्युच्यते। यदि तृतीयम् अज्ञानं चतुर्थादुत्पन्नम् इत्युच्यते तदा किं भवेत्? चतुर्थस्य उत्पत्त्यर्थं पञ्चमं, तस्योत्पत्त्यर्थं षष्ठम्। एवम् अनेकाज्ञानकल्पनं स्यात्। इत्युक्ते तत्र अनवस्थादोषः स्यात्।
अज्ञानपरम्परा क्वचिदपि न समाप्येत, अनन्ताज्ञानकल्पनं करणीयं भवेत् इत्यतः यदि अज्ञानस्य उत्पत्तौ आत्माश्रयादिदोषाः सन्ति इति पूर्वपक्षिणा उच्यते चेत् तदा वयं वदामः अज्ञानविषये अज्ञानस्य उत्पत्तौ आत्माश्रयादयो दोषाः न सन्ति। कुतो न सन्ति इत्युक्ते चेत् अज्ञानस्य अनादित्वात्। अज्ञानम् अनादि, तस्मात् तस्य उत्पत्तिरेव नास्ति। उत्पत्तौ सत्यामेव तेषां दोषाणां प्रसङ्गः। यदि अज्ञानस्य उत्पत्तिरेव नास्ति तर्हि उत्पत्तौ ते दोषाः आशङ्कितुं न शक्यन्ते। इत्यतः प्रथमः पक्षो निरस्तः, प्रथमः पक्षः समाहितो भवति। इदानीं ज्ञप्तौ वा इति द्वितीयः पक्षः। ज्ञप्तौ आत्माश्रयादिदोषाः इत्युक्ते अज्ञानस्य ज्ञानम्, अज्ञानस्य ज्ञानार्थम् अज्ञानस्य ज्ञानम् अपेक्षितम्। यदि पूर्वपक्षिणा एवमुच्यते तर्हि आत्माश्रयादिदोषाः अज्ञानस्य ज्ञाने भवन्ति, ज्ञप्तौ भवन्ति। यथा कस्यचित् अध्यासस्य ज्ञानार्थं पूर्वमेव तस्य ज्ञानम् अपेक्षितं भवति। यथा शुक्तौ रजताध्यासः, तत्र अध्यस्तस्य रजतस्य ज्ञानार्थं पूर्वमेव रजतस्य ज्ञानम् अपेक्षितं भवति। यदि पूर्वं रजतम् अनुभूतम् अन्यत्र, तदैव अस्मिन् स्थले शुक्तौ रजतस्य ज्ञानं भवितुमर्हति। इत्युक्ते अध्यासस्य ज्ञानार्थं ज्ञानम् अपेक्षितम् इत्यायाति। तथैव सिद्धान्तिना तु अज्ञानम् अध्यासः एव स्वीक्रियते, अज्ञानमपि अध्यस्तमेव स्वीक्रियते। यदि अज्ञानम् अध्यस्तं तर्हि तस्य अध्यस्तस्य अज्ञानस्य ज्ञानं कथं भवति? तस्य ज्ञानार्थं पूर्वमेव अज्ञानस्य ज्ञानमपेक्षितम्। इत्येवं ज्ञप्तौ ज्ञानविषये आत्माश्रयादिदोषाः शङ्क्यन्ते चेत् तत्र समाधानम् अज्ञानस्य यज्ञानं वर्तते, अज्ञानस्य यो अनुभवो वर्तते, सः अनुभवोऽपि नित्यः एव। साक्षिचैतन्यभूतं नित्यमेव तस्य अनुभवः इत्यतः
अज्ञानस्य ज्ञानार्थमपि अन्यत् किमपि नापेक्षते। तस्मात् ज्ञप्तौ अपि आत्माश्रयादिदोषाः न संभावयितुं शक्यन्ते। न च आत्माश्रयादिदोषप्रसङ्गः अज्ञानस्य विषये आत्माश्रयादिदोषप्रसङ्गो नास्ति। अनादित्वेन तन्निरासात्। कुतः? यदि उत्पत्तौ दोषाः शङ्क्यन्ते तस्य समाधानम् अनादित्वेन तन्निरासात्। अज्ञानस्य अनादित्वेन तस्य उत्पत्तिविषये दोषाः न संभवन्ति। अनादित्वेन उत्पत्त्यभावात्। अज्ञानस्य अनादित्वेन तस्य उत्पत्तिरेव नास्ति इति तस्य उत्पत्त्यर्थं किमपि नापेक्षितम्। अपि च यदि ज्ञप्तौ दोषाः शङ्क्यन्ते तस्य समाधानं स्वप्रकाशात्मन एव तज्ज्ञप्तिरूपत्वात्। यः स्वप्रकाशः आत्मा भवति, नित्यः भवति, तस्य नित्यस्य आत्मनः एव अज्ञानस्य ज्ञप्तित्वम् अभ्युपेयते। नाम अज्ञानविशिष्टं चैतन्यमेव तस्य अनुभवः। तस्मात् तत्र अन्यत् किमपि न अपेक्षते इत्यतः तत्र ज्ञप्तिविषये अपि दोषाः न सन्ति। अत्र ज्ञप्तिविषये दोषाः न सन्ति इत्यत्र न्यायरत्नावल्यां किञ्चित् व्याख्यातं तदिदानीं पठामि। उत्पत्तौ ज्ञप्तौ वा आत्माश्रयादिकं संभाव्यते तत्र ज्ञप्तेरनादित्वेन न आद्यम्। ज्ञप्तेः अनादित्वेन अज्ञानस्य या ज्ञप्तिः वर्तते, ज्ञप्तिः नाम ज्ञानम्, अज्ञानस्य ज्ञानम् अनादिः। तस्मात् आद्यं नाम ज्ञप्तौ आत्माश्रयादिकं न भवितुमर्हति। ज्ञप्तेरनादित्वे अपि यदि स्वप्रकाशत्वं न स्यात् तत्र मूले ज्ञप्तेः स्वप्रकाशात्मनः एव तज्ज्ञप्तिरूपत्वादित्युक्तम्। आत्मनः नित्यस्य तज्ज्ञप्तिरूपत्वमिति नोक्तं, किन्तु स्वप्रकाशस्य ज्ञप्तिरूपत्वमिति मूले उक्तं। तत् कुतः इत्यत्र उच्यते। तदा ज्ञप्तेः अनादित्वे अपि यदि स्वप्रकाशत्वं न स्यात्, यदि अज्ञानस्य ज्ञप्तिः यदि तस्य स्वप्रकाशत्वं न स्वीक्रियते तदा तस्यैव ज्ञप्तिरूपत्वे तस्यैव तज्ज्ञप्तिरूपत्वे यदि अज्ञानस्य ज्ञानं स्वप्रकाशं न भवति तर्हि तस्य ज्ञानस्य ज्ञानं कस्मात् भवेत् इति वक्तव्यं भवति। तत्र पुनरपि आत्माश्रयादीनां दोषाणां प्रसङ्गो वर्तते इत्यतः केवलं नित्यम् इत्यनुक्त्वा स्वप्रकाशज्ञप्तिरूपत्वम् इत्युक्तम्, स्वप्रकाशात्मनः इत्युक्तम्। नाम यदि अज्ञानस्य ज्ञानं नित्यम् एतन्मात्रमुच्यते चेत् तदा पुनरपि
एवं प्रष्टुं शक्यते तस्य नित्यज्ञानस्य ज्ञानं किमिति। नित्यस्य ज्ञानस्य ज्ञानं कुतो भवति इति पुनरपि तस्य ज्ञानस्य ज्ञानविषये प्रश्नः भवितुमर्हति। तस्मात् तस्यापि समाधानार्थमुक्तं स्वप्रकाशात्मनः एव तज्ज्ञप्तिरूपत्वादिति। केवलं नित्यम् इत्यनुक्त्वा स्वप्रकाशात्मनः तज्ज्ञप्तिरूपत्वादित्युक्तम्। तदेव अत्र व्याख्यायते। ज्ञप्तेः अनादित्वे अपि यदि स्वप्रकाशत्वं न स्यात्, ज्ञप्तिः अनादिः, तथापि यदि ज्ञप्तिः स्वप्रकाशं न भवेत् तदा तस्यैव तज्ज्ञप्तिरूपत्वे यदि ज्ञानम् एव ज्ञानस्य ज्ञानं नाम ज्ञानं तेनैव भास्यते, ज्ञानं तेनैव ज्ञानेन ज्ञायते, नाम ज्ञानं तस्यैव ज्ञानस्य विषयो भवति इत्युच्यते चेत् तत्र आत्माश्रयः स्यात्। पुनरपि ज्ञप्तौ आत्माश्रयः स्यात्। तयोः परस्परज्ञप्तिरूपत्वे यदि एकं ज्ञानं तस्य ज्ञप्त्यर्थम् अन्यज्ञानम् एवं क्रियते चेत् तत्र अन्योन्याश्रयः। एवम् अन्ये दोषाः ज्ञानस्य विषये अपि भवितुमर्हन्ति इत्यतः एवमुक्तं स्वप्रकाशात्मनः एव इति। स्वप्रकाशात्मनः एव तज्ज्ञप्तिरूपत्वात् इति ज्ञप्तौ आत्माश्रयादीनां दोषाणां समाधानमभिहितं भवति। तेन अग्रे पश्यामः। तेन अज्ञानाध्यासविशिष्टचैतन्ये अहङ्काराध्यासः। इदानीम् अध्यासः यः एतावत्पर्यन्तं सम्भावितः अध्यासः सः इदानीम् उपसंह्रियते, विस्तरेण उपसंहरति। विस्तरेण अध्यासविषयकस्य विचारस्य उपसंहारः क्रियते। तेन अज्ञानाध्यासविशिष्टचैतन्ये अहङ्काराध्यासः। आदौ आत्मनि अज्ञानम् अध्यस्यते। शुद्धे आत्मनि आदौ अज्ञानम् अध्यस्यते। अज्ञानाध्यासविशिष्टचैतन्ये यदा आत्मनि अज्ञानम् अध्यस्तं भवति तदा तच्चैतन्यम् अज्ञानाध्यासविशिष्टं भवति। अज्ञानाध्यासविशिष्टं चैतन्यं नाम पूर्वं तच्चैतन्यं शुद्धम् आसीत्। तस्मिन् शुद्धे चैतन्ये अज्ञानस्य अध्यासो भवति। यदा अज्ञानम् अध्यस्तं तदा तच्चैतन्यम् अज्ञानाध्यासविशिष्टं भवति। तस्मिन् अज्ञानाध्यासविशिष्टे चैतन्ये ततः परम् अहङ्काराध्यासः, अहङ्कारस्य नाम अन्तःकरणस्य अध्यासः भवति। एवम् अध्यासस्य क्रमः
अध्यासस्यापि क्रमो वर्तते। आदौ अज्ञानस्य अध्यासः, ततः परम् अहङ्कारस्य अध्यासः। यदा अहङ्कारः अध्यस्तो भवति तदा तच्चैतन्यम् अहङ्कारविशिष्टं भवति। अहङ्काराध्यासविशिष्टं चैतन्यं भवति। तद्विशिष्टे कामसङ्कल्पादीनाम् अहङ्कारधर्माणाम् इन्द्रियधर्माणां च कारणत्वबधिरत्वक्लीबत्वादीनाम् अध्यासः। ततः परम् अहङ्काराध्यासात् ऊर्ध्वं तद्विशिष्टे नाम अहङ्काराध्यासविशिष्टे चैतन्ये अहङ्कारधर्माणाम् अध्यासो भवति। अहङ्कारस्य धर्माः के? कामसङ्कल्पादीनां, कामः संकल्पः इत्येताः अन्तःकरणवृत्तयः एव तस्य धर्माः भवन्ति। एतेषां धर्माणाम् आत्मनि अध्यासो भवति। वस्तुगत्या एते आत्मनः धर्माः न भवन्ति। एते सर्वेपि अन्तःकरणस्य धर्माः भवन्ति, मनसः धर्माः भवन्ति। यथा बृहदारण्यके श्रूयते कामः संकल्पो विचिकित्सा श्रद्धा अश्रद्धा इत्येतत् सर्वं मन एव इति। एतेषां मनोधर्मत्वं श्रुत्या प्रतिपादितम्। तेषां धर्माणाम् अहङ्कारविशिष्टे अहङ्काराध्यासविशिष्टे आत्मनि अध्यासो भवति। कामसङ्कल्पादीनाम् अहङ्कारधर्माणाम् अध्यासः आदौ अहङ्कारस्य अध्यासः, ततः परम् अहङ्कारधर्माणाम् अध्यासः। तत्र अहङ्कारस्य अध्यासो वर्तते इत्यत्र किं प्रमाणम् इति चेत् अहमज्ञः इत्यस्माकम् अनुभवः एव तत्र प्रमाणम्। अहम् अज्ञः इति यदा वदामः तत्र अहम् इति अहङ्कारस्य भानं वर्तते। अहम् अपि च अज्ञः इत्यत्र अज्ञानविशिष्टस्य आत्मनो भानं वर्तते। तस्मात् अहमज्ञः इत्यनुभवेन अहङ्कारस्य अज्ञानविशिष्टे आत्मनि अध्यासः इत्येवं ज्ञातुं शक्यते। ततः परं कामसङ्कल्पादीनाम् अध्यासः अन्तःकरणधर्माणाम् अध्यासो भवति। तस्मादेव अहं कामी, अहं संकल्पवान् इत्येवं प्रतीतिर्भवति। अपि च इन्द्रियधर्माणाम्, इन्द्रियस्य धर्माणाम् अहङ्कारविशिष्टे आत्मनि अध्यासो भवति। अत्र इन्द्रियाणाम् अध्यासः इति नोच्यते। तत् कुतः इत्यग्रे स्पष्टो भविष्यति। इन्द्रियाणाम् अध्यासः इत्यनुक्त्वा
इन्द्रियधर्माणाम् अध्यासः इत्युच्यते। केते इन्द्रियधर्माः? काणत्वबधिरत्वक्लीबत्वादीनां काणत्वं। काणत्वं नाम एकमेव चक्षुः यस्य वर्तते सः काणः इत्युच्यते। तस्य धर्मः काणत्वं। बधिरत्वं, क्लीबत्वं, क्लैब्यं। तत्र काणत्वं बधिरत्वम् इत्येतौ धर्मौ ज्ञानेन्द्रिययोः धर्मौ भवतः। क्लीबत्वं तु कर्मेन्द्रियस्य धर्मो भवति। एतेषां धर्माणां पंगुत्वम्, एतेषां धर्माणाम् अध्यासो भवति। अहं काणः, अहं बधिरः इत्येते अनुभवाः अध्यासेनैव भवन्ति। इन्द्रियाणां तु परोक्षत्वात् न अपरोक्षधर्म्यध्यास इति सिद्धान्तः। तत्र इन्द्रियधर्माणाम् अध्यासः इत्येव कुतः उक्तम्? कुतो इन्द्रियाणाम् अध्यासः इति नोच्यते इति चेत् तस्य समाधानम् इन्द्रियाणि परोक्षाणि भवन्ति। इन्द्रियाणां परोक्षत्वात् तेषाम् अध्यासः अस्माभिः न अनुभूयते। इन्द्रियाणां परोक्षत्वात् न अपरोक्षधर्मि अध्यासः। तत्र यदा अध्यासो भवति तदा अध्यासस्य यदधिष्ठानं वर्तते सः यदि प्रत्यक्षः तर्हि तत्र अध्यस्तस्यापि प्रत्यक्षेणैव भानं स्यात्। यथा शुक्तिः इति अध्यासस्य अधिष्ठानमेव अत्र धर्मी इत्युक्तम्। शुक्तिरिति अयं धर्मी अपरोक्षो भवति। तस्मात् तस्मिन् अध्यस्तं यद् रजतं तदपि अपरोक्षमेव भवेत्। तथैव अत्र दार्ष्टान्ते अंतःकरणविशिष्टः अंतःकरणाध्यासविशिष्टः आत्मा, अहंकाराध्यासविशिष्टः आत्मा सः परोक्षो वा अपरोक्षो वा इति चेत् सः अपरोक्षः। अहंकारविशिष्टः आत्मा अपरोक्षः एव। अयम् अपरोक्षः अंतःकरणविशिष्टः आत्मा इन्द्रियाध्यासस्य धर्मी भवेत्। नाम इन्द्रियाध्यासस्य अधिष्ठानं भवेत्। यदि अयम् अपरोक्षः तर्हि इन्द्रियाध्यासस्यापि अपरोक्षता भवेत्। किन्तु तादृशः अपरोक्षः अनुभवः
अस्माकं न भवति। अहम् इन्द्रियाणि इति अपरोक्षा प्रतीतिः अस्माकं न भवति। तस्मात् तेषाम् अपरोक्षधर्म्यध्यासः नास्ति। अपरोक्षे धर्मिणि परोक्षाणाम् इन्द्रियाणाम् अध्यासः नास्ति इति सिद्धान्तः। तस्मात् इन्द्रियाणाम् अध्यासः अस्माभिः नोच्यते, किन्तु इन्द्रियधर्माणाम् अध्यासः भवति। तत्र किं प्रमाणमिति चेत् इन्द्रियधर्माणाम् अध्यासः अस्माभिरनुभूयते। अहं काणः, अहं बधिरः इति यदा वदामः तदा इन्द्रियधर्मैः सह अस्माकं तादात्म्यम् अस्माभिरनुभूयते। इत्येतदेव इन्द्रियधर्माणाम् अध्यासे प्रमाणम्। किन्तु तथा इन्द्रियाणाम् अध्यासः अस्माभिर्नानुभूयते। तस्मात् सिद्धान्तिनः मते इन्द्रियाणाम् अध्यासः नास्ति, किन्तु इन्द्रियधर्माणाम् अध्यासो भवति। तद्विशिष्टे स्थूलदेहाध्यासो धर्मपुरस्कारेण एव अहं मनुष्यः इत्याद्याकारः न तु स्वरूपतः अहं देहः इत्यध्यासः। इदानीम् अस्माभिः अज्ञानाध्यासविशिष्टे आत्मनि इन्द्रियधर्मपर्यन्ताः अध्यस्ताः इत्येतत् दृष्टम्। ततः परम् इन्द्रियधर्माध्यासविशिष्टे आत्मनि ततोपि बहिर्भूतानां देहधर्माणाम् अध्यासो भवति। नाम स्थूलशरीरस्य धर्माणाम् अध्यासो भवति। तत्रापि स्थूलशरीरस्य स्वरूपस्यैव अध्यासः सिद्धान्तिना नाभ्युपेयते। कुतः? तादृशी प्रतीतिरस्माकं नास्ति। अहं देहः ईदृशी प्रतीतिः अस्माकं न भवति। अहं देहः इति प्रतीतिर्न भवति। मम देहः इत्येव वदामः, किन्तु देहस्य यः धर्मो वर्तते तद्धर्मपुरस्कारेण एव देहस्याप्यध्यासो भवति। यथा अहं मनुष्यः, अहं ब्राह्मणः, अहं सन्यासी इत्येताः प्रतीतयः अस्माकं भवन्ति। तस्मात् धर्मपुरस्कारेण एव देहस्याप्यध्यासो भवति, न देहत्वपुरस्कारेण एव, न स्वरूपेण एव इति सिद्धान्तिनः अभिप्रायः। तद्विशिष्टे स्थूलदेहाध्यासः, तद्विशिष्टे नाम इन्द्रियधर्माध्यासविशिष्टे आत्मनि स्थूलदेहाध्यासः, तत्र स्थूलदेहस्य अध्यासो भवति। किन्तु अस्मिन् स्थूलदेहाध्यासे कः विशेषः इत्युक्ते धर्मपुरस्कारेण एव
अहम मनुष्यः इत्याद्याकारः धर्मपुरस्कारेण एव अध्यासो भवति। नाम मनुष्यत्वादिधर्मपुरस्कारेणैव अध्यासो भवति, न तु स्वरूपतः। स्वरूपतो न भवति इत्युक्ते देहत्वादिधर्मपुरस्कारेण न भवति इत्यर्थः। नाम यादृशः अस्माकम् अनुभवो भवति तादृशः एव अध्यासः अभ्युपेयो भवति। यथा इदं रजतम् इत्यस्माकम् अनुभवश्चेत् तत्र तादृशः एव अध्यासः अवगन्तव्यो भवति। तथैव यस्मात् अस्माकम् अहं मनुष्यः इत्येतादृशः एव अनुभवो भवति इत्यतः अत्र मनुष्यत्वादीनामेव अध्यासो भवति। मनुष्यत्वादिधर्मपुरस्कारेण एव देहस्य अध्यासो भवति, न तु देहत्वादिधर्मपुरस्कारेण इति निर्णेतुं शक्यते। अहं देहः इत्यध्यासः न तु स्वरूपतः अहं देहः इत्यध्यासः। अहं देहः इति स्वरूपतः अध्यासो न भवति। नाम देहत्वधर्मपुरस्कारेण देहस्य अध्यासो न भवति, किन्तु मनुष्यत्वादिधर्मपुरस्कारेण देहस्य अध्यासो भवति इति कश्चन विशेषः। तथा प्रतीत्यभावात् कुतो अहं देहः इत्यध्यासः न आद्रियते इति चेत् तथा अस्माकं प्रतीतिर्नास्ति। तद्विशिष्टे च स्थौल्यादीनां देहधर्माणाम् अध्यासः। तद्विशिष्टे नाम मनुष्यत्वादि धर्मपुरस्कारेण देहाध्यास विशिष्टे आत्मनि स्थौल्यादीनां देहधर्माणाम् अध्यासः। स्थौल्यादयः अहं स्थूलः, अहं कृशः, अहं वृद्धः, अहं पुमान्, अहं स्त्री, एते सर्वेपि देहधर्माः भवन्ति। स्थौल्यं, कार्श्यं, पुंस्त्वं, स्त्रीत्वं, वार्धक्यं, यौवनम्, एतत् सर्वं देहधर्माः एव भवन्ति इत्यतः तेषाम् अपि देहधर्माणाम् अध्यासः आत्मनि भवति, देहविशिष्टे आत्मनि भवति। तद्विशिष्टे एवं स्वदेहधर्माणाम् अध्यासः अभिहितः। इतः परम् अपि अध्यासो भवति। अध्यासानां परम्परा अत्रैव न समाप्यते। इतः परमपि अध्यासो वर्तते। तद्विशिष्टे बाह्यानां पुत्रभार्यादीनां साकल्यवैकल्यादिधर्माध्यासः। देहविशिष्टे देहधर्मविशिष्टे आत्मनि बाह्यानाम् अध्यासो भवति। बाह्यानां धर्माणाम् अध्यासो भवति। केते बाह्याः इत्युक्ते पुत्रभार्यादयः। पुत्रभार्यादीनां तेषां ये धर्माः वर्तन्ते साकल्यवैकल्यादिधर्माः। पुत्रस्य साकल्यं नाम पुष्टत्वं,
वैकल्यं नाम विकलत्वं। यदा पुत्रः पुष्टो भवति तदा अस्माकम् अभिमानो भवति, मम पुत्रः पुष्टः इत्यस्माकं हर्षो जायते। नाम तत्र आदौ पुत्रेण सह मम सम्बन्धः अध्यस्तो भवति। पुत्रेण सह मम सम्बन्धः, मम पुत्रः इति सम्बन्धः अध्यस्तो भवति मदीयत्वेन। तस्मात् मम पुत्रे ये धर्माः वर्तन्ते मम पुत्रे ये अभीप्सिताः धर्माः वर्तन्ते तेपि ममैव इति मम काचित् प्रतीतिर्भवति। अयमेव साकल्यादिधर्माध्यासः इत्युच्यते। साकल्यं नाम अभीप्सितः कश्चित् धर्मः। यं धर्मम् अहं मम पुत्रे द्रष्टुमिच्छामि सः धर्मः यदि मम पुत्रे वर्तते तदा मम हर्षो जायते। तादृशः धर्मः यः मयि हर्षं जनयति सः साकल्यम् इत्युच्यते। वैकल्यं नाम अनिष्टः कश्चित् धर्मः। यदि अनिष्टः कश्चित् धर्मः मम पुत्रे वर्तते, यथा मम पुत्रः कृशो जातः, रुग्णो जातः इत्येतत् तस्य वैकल्यम्। मम पुत्रः रुग्णो जातः इति चेत् मम दुःखं भवति। इदं दुःखं कुतो भवति इति चेत् तत्र अध्यासो वर्तते। आदौ मम तेन सह सम्बन्धः अध्यस्यते, ततः परं तस्य धर्मेण सह मम सम्बन्धः अपि अध्यस्तो भवति। तस्मादेव तस्य धर्माः मम सुखस्य दुःखस्य च हेतुर्भवति। एवं चैतन्यस्यापि अहंकारादिषु देहपर्यन्तेष्वध्यासः संसर्गतः। एतावत्पर्यन्तम् आत्मनि अनात्मनः अध्यासः उक्तः। येन क्रमेण अज्ञानादि बाह्यविषयपर्यन्ताः अनात्मानः आत्मनि अध्यस्यन्ते इत्येतत् एतावत्पर्यन्तम् उक्तम्। अधुना अनात्मनि आत्मनः अध्यासः। अनात्मसु अज्ञानादि बाह्यवस्तुपर्यन्तेषु अनात्मसु आत्मनः अध्यासो भवति इत्येतदुच्यते। तत्र अन्योन्याध्यासः इतरेतराध्यासः इति अस्माभिरवगम्यते। अध्यासः प्रायः सर्वत्र अन्योन्याध्यासः एव भवति। यथा
अयं सर्पः इत्यध्यासो वर्तते चेत् तत्र किं कस्मिन् अध्यस्यते इति पृष्टे सति तत्र सर्पः रज्जौ अध्यस्तो वर्तते, नाम सर्पस्य रज्जौ अध्यासः अस्ति। यथा सर्पस्य रज्जौ अध्यासो वर्तते तथैव रज्जोः यः इदम् अंशः, इदंता इत्युच्यते, इदंता इति कश्चन अंशः वर्तते। तत्र रज्जौ वर्तमाना इदंता सर्पे अप्यध्यस्यते। आदौ सर्पः रज्जौ अध्यस्तो भवति, तदैव रज्जोः इदंता इदम् अंशः सर्पे अपि अध्यस्तो भवति। एवं तत्र अन्योन्याध्यासो वर्तते। तत्र कश्चन नियमो वर्तते, अध्यस्तस्यैव भ्रमे भानं भवति इति। कस्मिंश्चित् भ्रमे यः विषयः प्रतीयते सः विषयः अध्यस्तः एव भवेत्। अध्यासे प्रतीयमानाः विषयाः अध्यस्ताः एव भवेयुः। अनध्यस्तस्य विषयस्य भ्रमे भानं न भवति। तस्मात् यदा अयं सर्पः इति अस्माकं भ्रमज्ञानं भवति तत्र सर्पः इत्यंशः अयम् इत्यंशः उभावपि अध्यस्तावेव स्याताम्। तत्र सर्पस्यापि अध्यस्तत्वं वर्तते, अयम् इति अंशस्यापि। अयम् इत्यंशः इदन्ता इत्युच्यते, इदन्तायाः अपि अध्यस्तत्वमेव स्यात्। तत् कथं भवति इति चेत् सर्पस्य अध्यासः रज्जौ भवति, तदा रज्जौ वर्तमान इदन्ता अपि सर्पे अध्यस्यते इत्येवम् अन्योन्याध्यासो भवति, इतरेतराध्यासो भवति इति सिद्धान्तिनः अभिप्रायः। तथैव अस्मिन्नपि दार्ष्टान्ते अपि यथा अनात्मनः आत्मनि अध्यासो भवति तथैव आत्मनः अपि अध्यासः अनात्मनि भवति इति सर्वत्र इतरेतराध्यासः अस्माभिः स्वीक्रियते। तस्मादिदानीम् अनात्मनि आत्मनः अध्यासः उच्यते। एवं चैतन्यस्य अपि आत्मनः अपि अहंकारादिषु देहपर्यन्तेषु अत्र यदा चैतन्यमित्युक्तं तदा अज्ञानविशिष्टं चैतन्यं स्वीकार्यम्। अज्ञानविशिष्टस्य चैतन्यस्य नाम अज्ञानाध्यासविशिष्टस्य चैतन्यस्य अहंकारादिषु देहपर्यन्तेषु अध्यासो भवति
चैतन्यस्य अहंकारादिषु अध्यासो वर्तते, तस्मादेव अहंकारादिषु अस्ति इति बुद्धिरस्माकं भवति। अन्यथा अस्ति देहः अस्ति इति बुद्धिरप्यस्माकं न भवेत्। देहपर्यन्तेषु अध्यासः। अत्र कश्चन पदः किञ्चित् पदं वर्तते संसर्गतः इति। अत्र किञ्चित् वक्तव्यं। तत्र स्वरूपाध्यासः संसर्गाध्यासः इति द्विविधः अध्यासो भवति। यथा अयं सर्पः इति ज्ञानम्, अस्मिन् ज्ञाने सर्पस्य यः अध्यासो वर्तते सः अध्यासः स्वरूपाध्यासः इत्युच्यते। नाम तत्र सर्पस्य स्वरूपमेव नास्ति, तत्र रज्जुरेव अस्ति, सर्पं तत्र नास्ति एव। तस्मात् सर्पस्य स्वरूपमात्रं तत्र अध्यस्तम् इत्यतः सर्पस्य अध्यासः स्वरूपाध्यासः इत्युच्यते। ततः परं रज्जौ वर्तमानायाः इदन्तायाः अध्यासः सर्पे भवति। इदन्तायाः सर्पे अध्यासः भवति इति कथमुच्यते इति चेत् वस्तुगत्या सर्पे इदन्ता नास्ति। यस्मात् सर्पः पुरतो नास्ति तस्मात् सर्पे इदन्ता नास्ति। तस्मात् या इदन्ता वर्तते सा सर्पे अध्यस्ता अस्ति। तस्मादेव अयं सर्पः इत्यस्माकं प्रतीतिर्भवति। अयम् इत्यंशः सर्पे भाति। तस्मात् इदन्तायाः सर्पे अध्यासः भवति इत्येतद् वक्तव्यम्। किन्तु सा इदन्ता स्वरूपतः तत्र तिष्ठति। स्वरूपतः सा इदन्ता रज्जौ वर्तते। तस्मात् तस्य स्वरूपतः अध्यासः न अपेक्षितः। कुतः इति चेत् तस्य स्वरूपं तु वर्तते। स्वरूपतः इदन्ता अग्रे एव तिष्ठति। किन्तु तस्य सर्पेण सह यः संसर्गो वर्तते, सर्पेण सह इदन्तायाः यः सम्बन्धः वर्तते, यत् तादात्म्यरूपः सम्बन्धो वर्तते, सः अध्यस्तो भवति। इत्यतः इदन्तायाः सर्पे संसर्गाध्यासः इति सिद्धान्तः। नाम सर्पस्य रज्जौ स्वरूपाध्यासः, इदन्तायाः सर्पे संसर्गाध्यासः इत्येवम् अन्योन्याध्यासः अवगम्यते। तथैवात्रापि यदा आत्मनि अनात्मनः अध्यासो भवति सः कीदृशः अध्यासः इति पृच्छ्यते चेत् सः स्वरूपाध्यासो भवति। नाम अनात्मा वस्तुगत्या नास्ति, अनात्मनः स्वरूपस्यैव आत्मनि अध्यासो भवति। किन्तु आत्मा तु
आत्मनः स्वरूपं कदाचित् अध्यस्तं न भवति। आत्मा तु अनध्यस्तः स्वतः सिद्धः एव तिष्ठति। तस्य आत्मनः अनात्मसु यः अध्यासो भवति सः संसर्गाध्यासः एव। नाम आत्मनः संसर्गः, आत्मनः यत् रूपः संसर्गो वर्तते सः अध्यस्तो भवति। तस्मादत्र संसर्गतः इत्युक्तम्। आत्मनः चैतन्यस्य अनात्मसु यः अध्यासो भवति सः संसर्गाध्यासो भवति, न तु स्वरूपाध्यासः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम।